अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानाम् उपकाराय तस्मै पाणिनये नमः। नमः समेभ्यः संस्कृतानुरागिभ्यः विद्वद्भ्यश्च। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य कक्षामिमां प्रारभे। अधुना वयं प्रातिपदिकसंज्ञां पठामः। अष्टाध्यायी अनुसारमेव पठ्यते। अत्र सूत्रमस्ति, पुनः उदाहरणं वर्तते। अस्माभिः सरलतया अवगन्तुं शक्यते यत् प्रातिपदिकसंज्ञा विधायकं सूत्रं किं, पुनः काभ्यां सूत्राभ्याम् इयं संज्ञा विधीयते, कथं तत्र विभागाः भवन्ति, बहवः विषयाः तत्र आलोच्यन्ते। अतः भवन्तः ससावधानं किञ्चित् पश्यन्तु, येन भवताम् उपकारः भविष्यति, भवतां स्पष्टता भविष्यति। परीक्षायाः पूर्वम् अवश्यम् अत्र स्पष्टता भवेत् इति विचिन्त्य अयं प्रयासः वर्तते। तर्हि प्रातिपदिकसंज्ञा इति अस्ति। प्रातिपदिकं तु एकं नाम एव अस्ति। संज्ञा इत्यस्य कः अर्थः? नाम एव। तर्हि यथा टी संज्ञा घू संज्ञा भवति, तथैव अत्र प्रातिपदिका एका संज्ञा। संज्ञा नाम नाम। तर्हि कस्य संज्ञा नाम कस्य नाम प्रातिपदिकम् अथवा केषां नाम प्रातिपदिकम्, अतः तस्मिन् विषये आलोचयामः। पश्यतु, प्रातिपदिकं नाम किम् इति आदौ प्रश्नः। तर्हि उच्यते, भाषायां ये शब्दाः क्रियावाचिनः न भवन्ति तेषां प्रातिपदिकसंज्ञा भवति। किमुक्तं? भाषायां ये शब्दाः सन्ति क्रियावाचिनः न भवन्ति इत्युक्तं, तर्हि तेषामेव प्रातिपदिकसंज्ञा भवति। यदि क्रियावाचिनः भविष्यन्ति तर्हि प्रातिपदिकसंज्ञा न भवति। यथा पश्यतु, बालक, पुस्तक, सिंह, गज, मृग, कुक्कुर, विडाल, स्त्री, पुरुष इत्यादयः। तर्हि यथा बालकः गच्छति, अत्र गच्छति इति क्रियावाची वर्तते शब्दः, परन्तु बालक क्रियावाची नास्ति, तर्हि बालक इति प्रातिपदिकसंज्ञा भवति एतस्य। तर्हि एवं प्रकारेण भाषायाः व्यवहारे यदा वयं भाषां व्यवहरामः, तस्मिन् सन्दर्भे ये शब्दाः क्रियावाचिनः न सन्ति, ये शब्दाः क्रियां न बोधयन्ति, ते शब्दाः नाम तेषां शब्दानां प्रातिपदिकसंज्ञा भवति इति अस्माभिः स्पष्टं ज्ञातव्यं। तर्हि अत्र पश्यतु, प्रातिपदिकं द्विविधं भवति। एतत् प्रातिपदिकं द्विविधं वर्तते। यदि परीक्षायां प्रश्नः आगच्छति, प्रातिपदिकं कतिविधं? द्विविधं भवति। किं किम् अत्र द्रष्टुं शक्यते। एतत् प्रातिपदिकं द्विविधं वर्तते। एकं तु अव्युत्पन्नम्, एकं व्युत्पन्नं। प्रातिपदिकं द्विविधमस्ति। एकमस्ति अव्युत्पन्नं प्रातिपदिकम्, एकमस्ति व्युत्पन्नं प्रातिपदिकं। तर्हि अव्युत्पन्नं नाम किं? व्युत्पन्नं नाम किं? न व्युत्पन्नम् अव्युत्पन्नं। यस्य व्युत्पत्तिः सम्भवति तद् व्युत्पन्नं भवति। यस्य व्युत्पत्तिः न सम्भवति तत् अव्युत्पन्नं भवति। तर्हि एतयोः विषये वयं स्पष्टतया ज्ञातुं शक्नुमः। तर्हि पश्यामः, अव्युत्पन्नं नाम किं। तर्हि अव्युत्पन्नं प्रातिपदिकं यथा अत्र उदाहरणं दीयते, यत्र प्रकृतिः प्रत्ययश्च इमौ पृथक् कर्तुं न शक्येते तत् अव्युत्पन्नं प्रातिपदिकम् इति कथ्यते। यत्र वयं प्रकृति पुनः प्रत्यय उभयोः पृथक्करणं न सम्भवति, यत्र वयं प्रकृतिः प्रत्ययश्चैव पृथक् कर्तुं न शक्नुमः, तदेव अव्युत्पन्नं प्रातिपदिकं भवति। यथा पश्यतु, इदानीं वयं वदामः डित्थ, प्रकृति पुनः प्रत्यय। प्रत्यय नाम किं? प्रकृति नाम किम्? इदानीं चिन्तयतु, बालक अस्ति। तर्हि बालक इत्यस्य यदि वयं पश्यामः, बालक प्लस् सु अथवा बालक इत्यस्य बलधातु पुनः णुवुल् प्रत्यये बालक भवति। नायक इत्यस्य तत्र प्रकृति पुनः प्रत्यय भिन्नतया पृथक् कर्तुं शक्नुमः। परन्तु अत्र अव्युत्पन्नं प्रातिपदिकं यद् भवति तत् प्रातिपदिकं किमिति चेत्, अत्र प्रकृतिः का, प्रत्ययः कः इति पृथक्तया द्रष्टुं न शक्यते। अतः पृथक्करणं न सम्भवति। यदि पृथक्करणं न सम्भवति तर्हि व्युत्पत्तिः कथम्? अतः व्युत्पत्तिः नास्ति इति हेतोः एतद् अव्युत्पन्नं प्रातिपदिकं भवति। यथा उदाहरणानि डित्थ, कपित्थ, कुण्ड, पीठ इत्यादयः शब्दाः भवन्ति। तर्हि एतेषां
केन सूत्रेण प्रातिपदिकसंज्ञा भवति? एतेषां प्रातिपदिकसंज्ञा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण भवति। इदानीम् उदाहरणं पश्यतु, डित्थ इति अस्ति। तर्हि डित्थ इति अव्युत्पन्नं वर्तते, परन्तु अव्युत्पन्नप्रातिपदिकस्य प्रातिपदिकसंज्ञा केन सूत्रेण भवति? अर्थवत् अधातुरप्रत्ययः प्रातिपदिकम्। अस्य पदच्छेदः पश्यतु, अर्थवत्। अर्थवत् नाम किं? यतोहि प्रातिपदिकं नपुंसकलिङ्गे अस्ति। यथा गुणः अस्य अस्ति इति गुणवान्, तथैव अर्थः अस्य अस्ति इति अर्थवान्। पुल्लिङ्गे अर्थवान्, स्त्रीलिङ्गे अर्थवती, नपुंसकलिङ्गे अर्थवत्। तर्हि डित्थ अर्थवत् अस्ति, अर्थवान् वर्तते शब्दः। पुनः अधातुः, न धातुः अधातुः, यथा पठ, लिखि, हस् इति धातवः सन्ति, परन्तु डित्थ इति धातुः वा नास्ति, तर्हि एषः अधातुः वर्तते। पुनः अप्रत्ययः, प्रत्ययः अपि नास्ति। डित्थ इति प्रत्ययः न वर्तते, न प्रत्ययः अप्रत्ययः। पुनः प्रातिपदिकम्, एतद् एव प्रातिपदिकं भवति, प्रातिपदिकं संज्ञा वर्तते। तर्हि प्रातिपदिकम् अव्युत्पन्नं यत् अस्ति तस्य प्रातिपदिकसंज्ञा अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण विधीयते। अर्थवत् भवतु, अधातुः भवतु, अप्रत्ययः भवतु। तर्हि धातुं प्रत्ययं प्रत्ययान्तं, प्रत्यय इति ग्रहणेन प्रत्ययग्रहणे प्रत्ययान्तस्य ग्रहणम् इति परिभाषा वर्तते। तर्हि प्रत्ययान्तं नाम यस्य यस्य शब्दस्य अन्ते प्रत्ययः वर्तते। इदानीं पश्यतु, बालक प्लस् सु, तर्हि बालकः भविष्यति। इदानीं बालकः इत्यस्य अन्तिमे प्रत्ययः अस्ति खलु, सुप्रत्ययः। तर्हि एतत् प्रत्ययान्तम् अस्ति। तर्हि प्रत्ययान्तं प्रातिपदिकं न भवति। तर्हि किमुक्तं? धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं भवति। अर्थवत् भवेत्, अर्थवत् आवश्यकः, अर्थः आवश्यकः। अधातुः धातुं त्यक्त्वा, अप्रत्ययः प्रत्ययं त्यक्त्वा, प्रत्ययान्तमपि त्यक्त्वा, यस्य अन्तिमे प्रत्ययः वर्तते तदपि न प्रातिपदिकं भवति। तर्हि अत्र प्रत्ययान्तं प्रत्ययं धातुं त्यक्त्वा अर्थवत् शब्दस्वरूप, अर्थवत् इति उक्तं, तत् प्रातिपदिकं भवति इति ज्ञातं। तर्हि अव्युत्पन्नं प्रातिपदिकं केन सूत्रेण विधीयते? अर्थवदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन। तदनन्तरं व्युत्पन्नं प्रातिपदिकम् आगच्छति। तर्हि व्युत्पन्नं प्रातिपदिकं नाम किं? यत्र प्रकृतिः पुनः प्रत्ययश्चैव पृथक् कर्तुं शक्यते, अत्र पृथक्करणं सम्भवति। उभयोः प्रकृतिप्रत्यययोः पृथक्करणं सम्भवेत्, तत्र व्युत्पन्नं प्रातिपदिकम् इति कथ्यते। यथा पश्यतु, पाचकः, अत्र पच् धातुः अस्ति, डुपचस् पाके इति अस्ति, डुपचस्, डुपचष, डुपचाष् इति एवं। तर्हि अत्र शकारस्य हलन्त्यं सूत्रेण इत्संज्ञा, पुनः डु इत्यस्य आदिरि इ टुडवः इत्यनेन इत्संज्ञा, चकार उत्तरवर्ती अकारस्य उपदेश अजनुनासिक, अनुनासिक अस्ति, अतः इत्संज्ञा भवति। तर्हि तस्य लोपः नाम इतः लोप, यस्य यस्य इत्संज्ञा तस्य तस्य लोपः, तर्हि शेषः भवति पच् एव। तर्हि पच् प्लस् णुवुल्, लकारस्य हलन्त्यं सूत्रेण इत्संज्ञा, णकारस्य चुटु सूत्रेण इत्संज्ञा। उ इत्यस्ति, उ इत्यस्य युवोर्नाकौ इति सूत्रेण उकारस्थाने अक आदेशः भवति। तर्हि पच् प्लस् अक, यतोहि णुवुल् प्रत्ययः अणीति अस्ति, अतः अणीति प्रत्ययः णकारस्य इत्संज्ञा भवति चुटु सूत्रेण, अतः अणीति प्रत्ययः परे भवति चेत् उपधायाः दीर्घः भवति, अत उपधायाः इति सूत्रेण। तर्हि पच् इत्यस्य उपधायां कः अस्ति? अलवन्त्यात् पूर्व उपधा, अन्तिम अलः पूर्वं, तर्हि अन्तिम अल् च चकारात् पूर्वं कः अस्ति? अ, पकार उत्तरवर्ती अ, तर्हि अ इत्यस्य दीर्घः भवति आ। पाच् प्लस् अक, पाचक। तर्हि पाचक इत्यत्र कः, का प्रकृतिः? पच् इति प्रकृतिः। प्रत्ययः कः? णुवुल्। तर्हि यत्र प्रकृतिः प्रत्ययः पृथक् कर्तुं शक्यते तद्व्युत्पन्नं प्रातिपदिकं भवति। तथैव पच् तृच् पक्ता, पच् प्लस् तुमुन् पक्तुं, पठ् प्लस् तृच् पठिता, पठ् प्लस् तव्यत् पठितव्यं।
तर्हि अत्र किमस्ति एतदपि प्रातिपदिकं भवति परन्तु अत्र प्रकृति पुनः प्रत्यय उभयोः पृथक्करणं सम्भवति तत्र व्युत्पत्तिः भवति अतः व्युत्पन्नम् इति उक्तं तर्हि एतत् व्युत्पन्नं प्रातिपदिकं भवति प्रत्ययान्तं तु न गृह्यते इदानीं पश्यतु अत्र प्रकृतिप्रत्ययोः पृथक्करणम् अस्ति अतः प्रातिपदिकं भवति तर्हि एतेषां प्रातिपदिकसंज्ञा केन सूत्रेण यतोहि अर्थपदधातुरप्रत्ययः प्रातिपदिकम् इत्यनेन तु न भविष्यति यतोहि तत्र उक्तं प्रत्ययान्तस्य ग्रहणमपि न भवति तर्हि पाचक इत्यत्र अन्तिमे णुवुल् प्रत्ययः अस्ति पठिता इत्यत्र णुवुल् प्रत्ययः अस्ति पक्तुम् इत्यत्र तुमुन् प्रत्ययः अस्ति पठितव्यम् इत्यत्र तव्यत् प्रत्ययः अस्ति तर्हि प्रत्ययान्तः अस्ति तर्हि एतस्य व्युत्पन्नप्रातिपदिकस्य प्रातिपदिकसंज्ञा केन सूत्रेण विधीयते कृत्तद्धीतसमासाश्च इति सूत्रेण तर्हि कृत्तद्धीतसमासाः च इति कथनेन प्रातिपदिकम् इति अनुवर्तते कृत् तद्धित समास नाम कृत्तत् कृदन्त तद्धितान्त समासान्त समासाः समस्तपदानि एतानि अपि प्रातिपदिकानि भवन्ति तर्हि कृत् तद्धित समासाः कृच्च तद्धितश्च समासश्च कृत् तद्धित समासाः च नाम प्रातिपदिकं यथा अर्थवतधातुरप्रत्ययः किं प्रातिपदिकं तथैव कृत् तद्धित समासाः च कथनेन प्रातिपदिकं भवति यथा पश्यतु अत्र कृत् प्रत्ययान्तः भवतु तद्धित प्रत्ययान्तः भवति इदानीं पश्यतु अत्र कृत् प्रत्ययः अस्माभिः पाचक इत्यत्र विहितं परन्तु इदानीं दशरथ अस्ति दशरथस्य अपत्यं पुमान् दासरथी ई प्रत्ययः विधित्वा दासरथी इति भवति इदानीं दासरथी कथनेन रामचन्द्र आगच्छति तर्हि दासरथी अपि प्रातिपदिकं भवति परन्तु अत्र तद्धित प्रत्ययः अस्ति समास इत्यत्र इदानीं राज्ञः पुरुषः राजन् अपि प्रातिपदिकं परन्तु राजपुरुषः पुरुषः अपि प्रातिपदिकं परन्तु उभयोः समासः भवति राजपुरुष अपि इदानीं प्रातिपदिकम् एतस्यापि सप्तसु विभक्तिषु रूपं चलति राजपुरुषः राजपुरुषौ राजपुरुषाः राजपुरुषं राजपुरुषौ राजपुरुषान् एवं तर्हि कृत्तद्धीतसमासाः अपि प्रातिपदिकं भवति कृत्तद्धितसमासानामपि प्रातिपदिकसंज्ञा भवति परन्तु तत् प्रातिपदिकं कीदृशं व्युत्पन्नं प्रातिपदिकं वर्तते एवं प्रकारेण प्रातिपदिकं द्विविधम् इति अस्माभिः ज्ञातम् एकं तु भवति अव्युत्पन्नम् एकं भवति व्युत्पन्नम् अव्युत्पन्नप्रातिपदिकस्य प्रातिपदिकसंज्ञा विधीयते अर्थवतधातुरप्रत्ययप्रातिपदिकम् इत्यनेन व्युत्पन्नं यत् भवति पाचक लेखक गायक नेता वक्ता इत्यादीनां प्रकृतिप्रत्ययोः यदा पृथक्करणं सम्भवति तर्हि तस्य व्युत्पन्नप्रातिपदिकस्य प्रातिपदिकसंज्ञा भवति कृत्तद्धीतसमासाश्च इत्यनेन एवं प्रकारेण कृत्तद्धितान्तौ इति उक्तं कृत् तद्धितान्तौ नाम कृदन्त पुनः तद्धितान्त तद्धितप्रत्ययः अन्ते अस्ति चेत् तर्हि कृदन्त तद्धितान्त प्रत्यय नाम शब्दानां पुनः समासः यत्र वर्तते तत्रापि प्रातिपदिकसंज्ञा भवन्ति तर्हि कृत्तद्धितान्तौ समासाश्च प्रातिपदिकसंज्ञाः भवन्ति इति उक्तम् एवं क्रमेण प्रातिपदिकसंज्ञाविषये किञ्चित् ज्ञानं भवद्भिः प्राप्तं स्यात् इति मे मतिः यदि भवतां कृते अयं प्रयासः अरोचत भवद्भ्यः तर्हि भवन्तः लैक् कुर्वन्तु सब्स्क्रैब् कुर्वन्तु अन्येभ्यः मित्रेभ्यः प्रेषयन्तु येन सर्वेपि उपकृताः भवेयुः सर्वे सफलाः भवेयुः इति मे मतिः वर्तते अतः मित्राणि भवतां मार्गदर्शनं कामये प्रतिपुष्टिं यच्छन्तु कथं पाठनमस्ति अथवा कुत्रचित् परिवर्तनम् आवश्यकम् अस्तु मित्राणि वयं पुनर्मिलामः जयतु भारतं जयतु संस्कृतं धन्यवादः यदि एतावत्पर्यन्तं भवद्भिः सब्स्क्रैब् न कृतं तर्हि कुर्वन्तु येन नूतनानि चित्राणि अथवा वीडियोस् भवद्भिः प्राप्तुं शक्यते अस्तु पुनर्मिलामः धन्यवादः